मूकपञ्चशती पादारविन्दशतकं श्लोका 61-70। जनोऽयं सन्तप्तः जननि भवचण्डांशु किरणैः अलब्ध्वैकं शीतं कणमपि परज्ञानपयसः तमो मार्गे पान्तः तव झटिति कामाक्षि शिशिरां पदाम्बोजच्छायां परमशिवजाये मृगयते जयत्यम्ब श्रीमन्नखकिरणचीनांशुकमयं वितानं बिभ्राणे सुरमुकुटसङ्घट्टमसृणे निजारुण्यक्षौमाः तरणवति कामाक्षि सुलभा बुधैः संविन्नारी तव चरणमाणिक्यभवने प्रतीमः कामाक्षी स्फुरिततरुणादित्यकिरण श्रियो मूलद्रव्यं तव चरणम् अद्रीन्द्रतनये सुरेन्द्राशामा पूरयति यदसोध्वान्तमखिलं दुनीते दिग्भागान् अपि च महसा पाटलयते महाभाष्यव्याख्या पटुशयनम् आरोपयति वा स्मरव्यापारेर्ष्या पिशुननिटिलं कारयति वा द्विरेफाणामध्यासयति सततं वादिवसतिं प्रणम्रान् कामाक्ष्याः पदनलिनमाहात्म्यगरिमा विवेकाम्भस्रोतः स्नपनपरिपाटी शिशिरिते समीभूते शास्त्र स्मरणहलसङ्कर्षणवशात् सतां चेतक्षेत्रे वपति तव कामाक्षि चरणौ महासंवित्सस्य प्रकरवरबीजं गिरिसुते दधानो मन्दार स्तबकपरिपाटीं नखरुचा वहन् दीप्तां शोणाङ्गुलि पटल साम्पेयकलिकम् अशोकोल्लासं नः प्रचुरयतु कामाक्षि चरणः विकासी वासन्तः समय इव ते शर्वदयिते न कांशु प्राचुर्य प्रसृमरमरालालिधवळः स्फुरन्मञ्जीरोध्यन् मरकतमः शैवलयुतः भवत्या कामाक्षी स्फुटचरणपाटल्यकपटः न दशोणाभिख्यो नगपतितनूजे विजयते दुनानं पङ्कौघं परमसुलभं कण्टककुलैः विकासव्यासङ्गं विदधदपराधीनमनिशं न केन्दुज्योत्स्नाभिः विशदरुचिकामाक्षि नितराम् असामान्यं मन्ये सरसिजमिदं ते पदयुगम् करेन्द्राया द्रुह्यति अलसगतिलीलासु विमलैः पयोजैर्मात्सर्यं प्रकटयति कामं कलयते पदाम्बोजद्वन्द्वं तव तदपि कामाक्षि हृदयं मुनीनां शान्तानां कथमनिशमस्मै स्पृहयते निरस्ता शोणिम्न चरणकिरणानां तव शिवे समिन्दाना सन्ध्यारुचिः अचलराजन्यतनये असामर्थ्यादेवं परिभवितुम् एतत् समरुचां सरोजानां जाने मुकुलयति शोभां प्रतिदिनम्।